पाशुर्पादेने लगरे बोद्भिलोहितः उदैनं गोपा अदसन्नदसन्नुदः च सदशो मृडयातिनः नमोऽस्तु नीलग्रीवाय साक्षाय मीडुके अतो देवस्यस्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्चदन्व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 
कपटिलो विशल्यो बाणवा उत अने सन्नस्यदायिकम आपुरस्यानि गङ्गदे जाते हेरेन्मे समासे बभूवते धनु तयस्मान् विश्वत्समया परिमुजा परिते दण्डवनु हेतिर्स्मान् प्रेतुष्माः अगोदयुत्सवारे अस्मन् निवेहितम् आवर्तनभूतासराक्षदे कुदे निषिद्धकल्याणां मुखा शिवो नः सुमना भवा नमस्त आयुधायान तदा यदिष्टरे उभभ्यां तदे नमो बाहुभ्यां तव धन्वने मानो महन्तमुदमानो मानो पदेः पितरं मोदमातरं मानः प्रिया सन्नवोरुदरेरिकः मानस्तोके तनये मान आयुधिमानो भोगुमानो से कुरेरिकः मानो पीरान्द्रभामिनो पदेरि हनुमन्तः सदम्बाहवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सक्पिञ्जराय नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो बबलुषाय व्याधिने नानां पदये नमो नमो निघ